अथ श्री अजितनाथजिनस्तुतिः। यस्य प्रभावात्त्रिदिवच्युतस्य क्रीडास्वपि क्षीवमुखारविन्द अजेयशक्तिर्भुवि बन्धुवर्गश्चकारनामाजित इत्यबन्धम्। अद्यापि यस्याजितशासनस्य सतां प्रणेतु प्रतिमङ्गलार्थं प्रगृह्यते नाम परं पवित्रं स्वसिद्धिकामेन जनेन लोके। यः प्रादुरासीत् प्रभुशक्तिभुम्ना भव्याशयालीनकलङ्कशान्त्यै महामुनिर्मुक्तघनोपदेहो यथारविन्दाभ्युदयाय भास्वान्। येन प्रणीतं पृथुधर्मतीर्थं ज्येष्ठं जना प्राप्य जयन्ति दुःखम्। गाङ्गं हृदं चन्दनपङ्कशीतं गजप्रवेका इव घर्मतप्ता। सब्रह्मनिष्ठ सममित्रशत्रुर्विद्याविनिर्वान्तकषायदोषा लब्धात्मलक्ष्मीरजितो जितात्मा जिनश्रियं मे भगवान् विधत्ताम्। जिनश्रियं मे भगवान् विधत्ताम्। जिनश्रियं मे भगवान् विधत्ताम्।